ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ त्यान्नुक्षत्रियान् अव आदित्यान् या आतिशामहे समृळीकान् अभिष्टये मित्रो नो अत्यं हतिं वरुणः पश्यदर्यमा आदित्यासो यथा आविदुः तेषां हि चित्रमुक्थ्या अम्बरो ओथमस्ति दाशुषे आदित्यानामरङ्कृते महिवो महतामवो वरुणमित्रार्यमन् अवांस्यावृणीमहे। जीवान्नो अभिधे एतनादित्यासः पुरा हथात् कद्धस्तः हवनश्रुतः यद्वः शान्ताय सुन्वते वरोऽथमस्ति यच्छर्दिः तेना नो अधिवोचत। अस्ति देवा अंहोरुर्वस्ति रत्नमना आगसः आदित्या अद्भुतैनसः मानस्येतुः महे वृणक्तु नस्परे इन्द्र इद्धिश्रुतो वशे। मानो अमृचारिपूर्णां वृजिनानामविष्यवः देवा अभिप्रमृक्षत उतत्यामदिते मह्यहं देव्युपब्रुवे समृळीकामभीष्टये पश्यिदीने गभीर आन् उग्रपुत्रे जिघांसतः माकिस्तोकस्य नोरिषत। अनेहो न उरुव्रज उरु ऊचि विप्रसर्तवे कृधितोकाय जीवसे ये मूर्धानाः क्षितेनामदब्दासस्वयशसः व्रता रक्षन्ते अद्रुहाः। तेन आस्नो वृका आणामादित्यासो मुमोचत स्तेनं बद्धमिवादिते अपोषुण इयं शरुरादित्या अपदुर्मतिः अस्मदेत्वजग्नुषे। शश्वद्धिवः सुदानव आदित्या ऊतिभिर्वयं पुरा नूनं बुभुज्महे शश्वन्तं हि प्रचेतसः प्रतियन्तं चिदेन सह देवा आः कृणुथ जीवसे। तत्सु नो नव्यं सन्न्यस आदित्या यन्मुमोचते बन्धाद्बद्धमिवादिते नास्माकमस्ति तत्तर आदित्यासो अतिष्कदे यूयमस्मभ्यं मृळत। मानो हेतिर्विवस्वत आदित्याः कृत्रिमा शरोः पुरानुजरसो अवधेत विशुद्वेषोऽव्यं हतिमादित्यासो विसंहितं विश्वग्विवृहतारपाः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।